अस्य श्रीवाराही कवचस्य त्रिलोचनऋषिः अनुष्टुप् श्री वाराही देवता ॐ बीजं ग्लौं शक्तिः स्वाहेतिकीलकं मम सर्वशक्ति ृनाचनाद्धे जपे विनियोगः ध्यानं ध्यात्वेन्द्रनीलवर्णाभां चन्द्रसूर्याग्निलोचनां विधिविष्णुहरेन्द्रादिमातृभैरवसेविता ज्वलन् मणिगणप्रोक्तमकुटामाविलम्बिताम् अस्त्रशस्त्राणि सर्वाणि तत्तत्कार्योचितानि च एतैः समस्तैर्विविधं बिभ्रति मुसलं हलं वाराही देवि कवचं भुक्तिमुक्तिफलप्रदम् पठे त्रिसन्ध्यं रक्षार्धं घोरशत्रुनिवृत्तिदं वार्ताली मे शिरः पातु घोराहि फालमुत्तमं नेत्रे वराहवदरा पातु कर्णौ तथाञ्जनी घ्राणं मे रुन्धिनी पातु मुखं मे पातु जम्भि पातु मे मोहिनी जिह्वा जिह्वातं कंठमादरात स्कंधौ मे पंचमी पातु भुजौ महिषवाहना सिंहारूढ़कुचमृगािता नाभिच शंखिणी पा पृष्ठ चक्रिणी खड्गं पातु च कट्यां मे मेढ्रं पातु च खेदिनी गुदं मे क्रोधिनी पातु जघनं स्तम्भिनी तथा चण्डोच्चण्डश्चोरुयुग्मं जानुनी शत्रुमर्दिनी जङ्घाद्वयं भद्रकाली महाकाली च गुल्फयोः पादाद्यङ्गुलिपर्यन्तं पातु चोन्मत्तभैरवी सर्वाङ्गं मे सदा पातु कालसङ्कर्षणि तथा युक्तायुक्तस्थितं नित्यं सर्वपापात् प्रमुच्यते सर्वे सामर्थ्य संयुक्तं भक्तरक्षणतत्परम् समस्तदेवता सर्वं सव्यं विष्णोः पुरार्धने सर्वशत्रुविनाशाय शूलिना निर्मितं पुरा सर्वभक्तजनाश्रित्य सर्वविद्वेष संहतिः वाराही कवचं नित्यं त्रिसन्ध्यं यः पठे नरः तथाविधं भूतगणा न स्पृशन्ति कदाचन आपदशत्रुचोरादिग्रहदोषाश्च सम्भवाः माता पुत्रं यथा वत्सं धेनुः पक्ष्मेवलोचनं तथाङ्गमेव वाराहि रक्षा रक्षाति सर्वदा रक्षा रक्षाति सर्वदा रक्षा रक्षाति सर्वदा रक्षा, रक्षा ఎలాంటి అనుభూతిని పొందారో మాకు మంచి కామెంట్స్ రూపంలో తెలియచేయండి అలాగే మీ అందరికీ తెలుసు కదా ఇలాంటి వీడియోస్ మీకు మరిన్ని కావాలి అంటే మన సంగీత సాధనాంజలి ఛానల్ని అలాగే సింగ్ విత్ గీతాంజలి ఛానల్ని షేర్ చేయండి లైక్ చేయండి సబ్స్క్రైబ్ చేయండి బెల్లైకాన్ని క్లిక్ చేయండి తరువాత వీడియోలో మరొక చక్కటి పాటతో మళ్ళీ తిరిగి కలుసుకుందాం